अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। ग्राह्यग्राहकत्व विषये अस्माकं चर्चा चलति। तत्र अहं पश्यामि यो य उच्चार्यते शब्दः नियतं न स कार्यभाक् अन्यप्रत्यायने शक्तिः न तस्य पद्यते इति पर्यन्तम् अस्माकं एतद् अभवत् न एषा कारिका जाता अभवत्। कियत् पर्यन्तम् अभवत्? 61 पर्यन्तम् अभवत्। एतद् अभवत् उच्चारण परतः एतद् अभवत्। ओके तद् न अभवत्। अस्तु एतद् न अभवत्। अस्तु उच्चारितस्य कार्यभागभावे तर्हि उच्चारितस्य कार्यभाक्त्वं नास्ति। तत्र सम्यक् न श्रूयते। सम्यक् न श्रूयते वा? न, मध्ये मध्ये कट् भवति। एवं तस्य नेट्वर्क् प्राब्लम् अस्ति। एकनिमेषः अहं मम मोबैल् तः कनेक्ट् करिष्यामि। एकनिमेषः। तर्हि तत्र अस्तु वयम् आरम्भं कुर्मः। तर्हि उच्चारितस्य शब्दस्य कार्यकारित्वं नास्ति इति अस्माकं चर्चा चलति। अग्निर्ढक् इति सूत्रे उच्चारितस्य शब्दस्य कार्यभाक्त्वं नास्ति। तत्र ठक् प्रत्ययः वा किमपि न भवति। लक्ष्यस्थे अग्निशब्दे कार्यं भवति। तेन कारणेन उच्चारितात् शब्दात् कार्यं न भवति। यदा ठक् प्रत्ययः उच्चारित अग्निशब्दात् न भवति तत्तु लक्ष्यस्थ अग्निशब्दात् भवति इति उक्तं। स एव चर्चा भवति। तस्मिन् विषये इतोपि विवरणं करोति। इतोपि तत्र एका कारिका विषयः स एव उच्चारितस्य कार्यभाक्त्वं न इति। उच्चारितस्य कार्यभाक्त्वं न इति। तस्मिन् विषये इतोपि अग्रे एकं प्रतिपादयति। तदर्थं तत्र कारिका अस्ति। वयं पठामः कारिकां। तदर्थम् अग्रे वर्णनं करिष्यामि। उच्चरन् परतन्त्रत्वात् गुणं कार्येण युज्यते। गुणकार्येण अस्ति। गुणकार्येण युज्यते। तस्मात् तदर्थै कार्याणां सम्बन्धः परिकल्प्यते।
सम्बन्धः परिकल्प्यते। परिकल्प्यते। पुनरपि एकवारम् उच्चरन् परतन्त्रत्वात् उच्चरन् परतन्त्रत्वात् गुणः कार्यैर्न युज्यते। गुणः कार्येन युज्यते। तस्मात् तदर्थैकार्याणाम् तस्मात् तदर्थैकार्याणां सम्बन्धः परिकल्प्यते। सम्बन्धः परिकल्प्यते। एवमस्ति। तर्हि अत्र इदानीम् एतस्य पश्यामः पदच्छेदं पश्यामः। प्रथमम् उच्चरन् परतन्त्रत्वात् गुणः कार्यैः न युज्यते। तस्मात् तदर्थैः कार्याणां सम्बन्धः परिकल्प्यते इति पदच्छेदः। उच्चरन् परतन्त्रत्वात् गुणः कार्यैः न युज्यते। तस्मात् तदर्थैः कार्याणां सम्बन्धः परिकल्प्यते। तत्र एवमस्ति। उच्चरन् उच्चरन् इति आरम्भः। उच्चरन् इति उच्चार्यमाणः शब्दः। उच्चरन् इति शब्दः शब्दः इति ब्राकेट् मध्ये देयम्। उच्चरन् शब्दः अर्थात् उच्चार्यमाणः शब्दः। यदा उदाहरणाय अग्नेर्ढक् इत्यादि सूत्रेषु उच्चार्यमाणः शब्दः इत्यर्थः। सूत्रे उच्चार्यमाणः शब्दः अग्नेर्ढक् इत्यादि सूत्रेषु उच्चार्यमाणः शब्दः इति उच्चरन् शब्दः। परतन्त्रत्वात् तस्मिन् विषये वयं पूर्वमेव उक्तवन्तः। परतन्त्रत्वं नाम अर्थप्रत्यायनार्थत्वात् अर्थप्रत्यायनं तस्य उद्देशः नाम अर्थबोधकत्वमेव अस्ति। सूत्रे उच्चार्यमाणः शब्दः परतन्त्रत्वात् परतन्त्रत्वात् इत्युक्ते तस्य उद्देशः नाम परतन्त्रमस्ति। परतन्त्रं नाम अर्थप्रत्यायनत्वम् अर्थबोधकत्वमेव तस्य कार्यमस्ति। तावत् सीमितं कार्यम् अथवा मर्यादितं कार्यमस्ति। तर्हि अर्थप्रत्यायकत्वात् अर्थप्रत्यायनार्थत्वात् अर्थात् उच्चार्यमाणः शब्दः सूत्रे अग्निर्ढक् इत्यादि स्थानेषु उच्चार्यमाणः शब्दः परतन्त्रत्वात् इत्युक्ते अर्थप्रत्यायनार्थत्वात् किं भवति? तत्र किञ्चित् वयम् एकं शब्दं योजयामः। बोध्य अर्थस्य इति। बोध्य अर्थस्य गुणः भवति। बोध्य अर्थस्य गुणः भवति। उच्चरन् शब्दः परतन्त्रत्वात् बोध्यस्य अर्थस्य गुणः भवति। बोध्यबोधक संबंधः। सूत्रे उच्चारितः शब्दः बोधकः तेन यस्य अर्थस्य बोधः भवति सः बोध्यः इति बोध्यबोधक संबंधः अस्ति। तत्र बोध्यः अर्थः भवति। बोधकः शब्दः भवति। बोधकः बोध्यः अर्थः। तर्हि बोधकः शब्दः उच्चार्यमाणः शब्दः अर्थप्रत्यायनार्थत्वात् गुणः भवति। गुणः भवति इत्युक्ते विशेषणं भवति इत्यर्थः। तद् विशेषणं भवति अर्थस्य। शब्दः अर्थस्य विशेषणं भवति। एतदेव कार्यं पूर्वमपि प्रतिपादितमस्ति, किञ्चित् भिन्नप्रकारेण प्रतिपादितमस्ति। तर्हि किमस्ति? बोध्यार्थस्य गुणः भवति इत्यर्थः।
शब्दः अर्थस्य गुणः भवति इति सारांशः। शब्दः अर्थस्य विशेषणं भवति। गुणः नाम अर्थे विशेषणीभूतः भवति इति। गुणः नाम विशेषणीभूतः। यत्र यद् विशेषणीभूतं भवति तस्य कार्ये सः शब्दः कार्ये न युज्यते। स शब्दः कार्यैः न युज्यते। इत्युक्ते कार्यैः न युज्यते इत्युक्ते कार्यान्वययोग्यो न भवति। विशेषणं कार्यान्वययोग्यो न भवति। विशेषणस्य कार्यं केवलं बोधकम्, अर्थात् तत्र तस्य बोध्यस्य अर्थस्य अर्थप्रत्यायनं कृत्वा सः निवर्तते, सः शब्दः निवर्तते। तस्य कार्यभाक्त्वं नास्ति, तत् कार्ये न भवति इत्यर्थः। कार्ये न भवति, कार्ये तस्य किमपि योगदानं नास्ति तस्य। एवं यदा उदाहरणं वयं लौकिकं पश्यामः, यदा यदा तत्र एवं लौकिकं तत्र पश्यामः चेत् शुक्ला गौः इति उदाहरणं। शुक्ला गौः, शुक्ला गौः इत्यत्र तत्र विशेषणमस्ति शुक्ला, गौः इति विशेष्यमस्ति। शुक्ला गौः इत्यस्य किं लकः लाभः? शब्दः शुक्ला गौः तृणानि भुङ्क्ते इति उदाहरणं। शुक्ला गौः तृणानि भुङ्क्ते। पश्यतु, तत्र भुङ्क्ते इति क्रिया, सा क्रिया का करोति? का करोति? गौः करोति, गौ करोति, का करोति? गौ करोति। शुक्ला इति तस्य विशेषणमस्ति। शुक्ला गौ, शुक्ला तृणं न खादति, शुक्ला तृणं न खादति, गौ तृणं खादति। तर्हि कार्यभाक्त्वं गावः अस्ति, न तु तृणस्य। किमर्थं तृणस्य नास्ति? तृणं तत्र विशेषणमस्ति, गावः। तस्य कार्यं बोध्यस्य अर्थस्य बोधनं कृत्वा निवर्तते। तर्हि गौ तृणं खादति इति कृत्वा शुक्लवर्णः तृणं न खादति इति आशयः। शुक्लवर्णस्य कार्यं किमस्ति? बोधनं केवलं। किं बोधयति? तत्र भिन्नभिन्नवर्णानां गावः सन्ति, ततः शुक्ला गौः, तस्य बोधनमेव तस्य कार्यं। तत् समाप्य तद्बोधनं भवति, सः शब्दः निर्गतः, तस्य शब्दस्य कार्यं तत्र समाप्तं। तस्य कार्यभाक्त्वं नास्ति इत्यर्थः। एवमेव अग्नेर्ढक् इति शब्दे अपि, अग्नेर्ढक् इति सूत्रे सूत्रस्थ शब्दः एवमेव विशेषणमस्ति। तद् लक्ष्यस्थ शब्दं बोधयित्वा निवर्तते। लक्ष्यस्थ शब्दं बोधयित्वा निवर्तते। तेन सूत्रस्थ शब्दस्य कार्यभाक्त्वं नास्ति इति आशयः। तदेव तत्र उक्तं। पुनरपि एकवारं पश्यतु। तत्र उच्चरन् शब्दः परतन्त्रत्वात् बोध्यार्थस्य गुणः भवति। बोध्यार्थस्य गुणः भवति, बोध्यस्य अर्थस्य गुणः भवति। अतः एतदपि तत्र योजनीयम्। अतः कार्यैः न युज्यते। कार्यैः न युज्यते इत्युक्ते शास्त्रप्रक्रियाभिः सह न सम्बध्यते। शास्त्रप्रक्रियाभिः सह न सम्बध्यते। अर्थात तत्र अग्निशब्दात् ढक् प्रत्ययः भवति इत्यादि तत्र कार्य शास्त्र प्रक्रिया तत्र न भवति। कुत्र? सूत्रस्थ शब्दे। तस्मात् तदर्थैः कार्याणां सम्बन्धः, तस्मात् कार्याणां सम्बन्धः तदर्थैः परिकल्प्यते इति उक्तम्। तदर्थैः परिकल्प्यते।
परिकल्प्यते स्वीक्रियते। तस्मात् सूत्रे उच्चारितस्य शब्दस्य कार्यान्वय अभावात् इत्यर्थः। तस्मात् इत्यस्य तस्मात् इति शब्दस्य कः अर्थः? पूर्वोक्त अर्थः स्वीक्रियः। किं? सूत्रे उच्चारितस्य शब्दस्य कार्यान्वय अभावात् तदर्थैः तदर्थैः इत्युक्ते तदर्थैः इत्युक्ते लक्ष्यस्थैः अग्निशब्दादिभिः तदर्थैः तदर्थैः लक्ष्यस्थैः अग्निशब्दादिभिः कार्याणां कार्याणां नाम ढगादीनां यदा जराया जरसन्यतरस्याम् इत्यत्र सूत्रे वर्तमान जरा शब्दः लक्ष्ये वर्तमान जरा शब्दात् जरसादेशः। अग्नेर्ढक् इति सूत्रे वर्तमान शब्दात् न भवति, लक्ष्ये वर्तमानात् अग्निशब्दात् ठक् प्रत्ययः भवति। तदेव ठक् प्रत्ययः वा भवतु तत् कार्यमस्ति, जरसादेशः वा भवतु तत् कार्यमस्ति। तत्सर्वं कार्याणां ठगादीनां सम्बन्धः परिकल्प्यते स्वीक्रियते इत्यर्थः। परिक्रियते स्वीक्रियते इति। तत्र तद् इदानीं स्पष्टमस्ति। अर्थात् तस्मात् इति विशेषणानां कार्यकारित्वं नास्ति इति कारणेन अथवा सूत्रे उच्चारितस्य शब्दस्य कार्यान्वय अभावात् तदर्थैः इत्युक्ते लक्ष्यस्थैः अग्निशब्दादिभिः कार्याणां सम्बन्धः। लक्ष्यस्थ अग्निशब्देन सह तत्र कार्यादीनां कार्याणां सम्बन्धः ठकादीनां सम्बन्धः स्वीक्रियते। तावदेव वक्तव्यं। स्पष्टमस्ति, सरलमस्ति, स्पष्टमस्ति। तस्य कृते अहम् एकम् उदाहरणम् उक्तवान्, तदपि भवन्तः स्मर्तुं शक्नुवन्ति। तत्र एकं लौकिकम् उदाहरणम् अहम् उक्तवान्, तदेव यद् शुक्लागौः तृणानि भुङ्क्ते, शुक्लागौः तृणानि भुङ्क्ते इत्यत्र तत्र शुक्लागौः तृणानि भुङ्क्ते इत्यत्र शुक्ला इति विशेषणं तत्तु तृणानि न भुङ्क्ते। तत्र तस्य कार्यं केवलम् एतदेव अस्ति इति। तत्र भोजनक्रियायां तस्य विशेषणस्य अन्वयः नास्ति। गावः एव भोजनक्रियया सह अन्वयः भवति। तद् कारणं तत्र शुक्लशब्दः परतन्त्रः अस्ति इति आशयः। शुक्लशब्दः तत्र परतन्त्रः अस्ति, अर्थात् अन्येभ्यः गोभ्यः एतां गावं भिन्नं दर्शयति इत्यर्थः। एवमेवम् अग्निशब्दः अग्न्यादिशब्दाः अपि इतरशब्देभ्यः एतं शब्दं दर्शयति। इदानीं तावदुक्त्वा वयम् अग्रे गच्छामः। इदानीम् अग्रिमसंशयः अस्ति इतोपि। तर्हि एतावदुक्त्वा एतं कारिकां वयम् अत्र समापयामः। उच्चरन् शब्दः परतन्त्रत्वात् बोध्यार्थस्य गुणः भवति, अतः कार्यैः न युज्यते इति एकं वाक्यं। तस्मात् तदर्थैः इत्युक्ते लक्ष्यस्थैः अग्निशब्दादिभिः कार्याणां ठगादीनां सम्बन्धः परिकल्प्यते इति तत्र उक्तं। तदुक्त्वा अग्रे गच्छामः। एतत् पठामः एकवारम्। उच्चरन् परतन्त्रत्वात् क्या हुआ? जातम् गुणः कार्येण उच्यते। तस्मात्
कार्याणां तस्मात् तस्मात् तदर्थैः कारणं परिकल्प्यते। सम्बन्धः परिकल्प्यते। अस्तु, अग्रिमा कारिका सामान्यमाश्रितं यद्यत् सामान्यमाश्रित्यं यद्यत् उपमानोपमेययोः उपमानोपमेयोः तस्य तस्योपमानेषु तस्य तस्योपमानेषु धर्मोऽन्यो व्यतिरिच्यते। धर्मोऽन्यो व्यतिरिच्यते। पुनरेकवारं सामान्यमाश्रितं यद्यत् सामान्यमाश्रितं यद्यत् उपमानोपमेययोः उपमानोपमानयोः तस्य तस्योपमानेषु तस्य तस्योपमानेषु धर्मोऽन्यो व्यतिरिच्यते। धर्मोऽन्यो व्यतिरिच्यते। इदानीं कश्चन इतोपि अपरः संशयः अथवा आशंका। अग्निर्ठग् इति सूत्रे यः अग्निशब्दः अस्ति सः अग्निशब्दः लक्ष्यस्थ अग्निशब्दस्य बोधकः इति भवन्तः उक्तवन्तः। तेन कारणेन तत् परतन्त्रम् अस्ति इति उक्तवन्तः। राइट? स्पष्टं खलु? अग्निर्ठग् इति सूत्रे यः अग्निशब्दः तस्य उद्देशः नाम लक्ष्यस्थ अग्निशब्दस्य बोधकत्वं। तेन कारणेन अर्थप्रत्यायनत्वात् किं भवति? सः अर्थप्रत्यायकः भवति इति कृत्वा तस्य तत् परतन्त्रम् अस्ति इति उक्तं। परतन्त्रम् इत्युक्ते सः गुणः अर्थात् विशेषः। परतन्त्रम् इत्युक्ते गुणः। गुणः इत्युक्ते किमस्ति? विशेषणं। तत्पूर्वं वयं दृष्टवन्तः गुणः नाम विशेषणं। तेन कारणेन किं नास्ति? क्रियाकारित्वं नास्ति इति भवतां मतं। भवतां मतं किमस्ति? एवमेव अस्ति। वयं कथं कनेक्ट् कृतवन्तः? सूत्रस्थ सूत्रे अग्निर्ढक् इति सूत्रस्थ अग्निशब्दः लक्ष्यस्थ अग्निशब्दस्य अवबोधनाय अस्ति, बोधकत्वादस्ति। तेन परतन्त्रमस्ति। परतन्त्रम् इत्युक्ते तस्य गुणत्वं, गुणः विशेषणं। तेन कारणेन क्रियाकारित्वं नास्ति। क्रियाकारित्वं नास्ति इति कृत्वा ढक् प्रत्ययः सूत्रस्थ अग्निशब्दात् न भवति। अस्तु, इदानीं लक्ष्यस्थ यदस्ति, प्रयोगे यस्य अस्ति तस्य उच्चारणं तु न कृतमस्ति। यत्र लक्ष्यं भवति, लक्ष्ये यः अग्निशब्दः अस्ति तस्य अग्निशब्दस्य उच्चारणं तु न कृतमस्ति। कृतम् अग्निशब्दः कुत्र अस्ति? सूत्रे अस्ति। लक्ष्यस्थ अग्निशब्दस्य उच्चारणं न कृतमस्ति। उच्चारणं कस्य शब्दस्य कृतं? सूत्रस्थ शब्दस्य कृतं। राइट? भवतां कार्यं कुत्र भवति? लक्ष्यस्थ शब्दे भवति। लक्ष्यस्थ शब्दस्य उच्चारणं कृतमस्ति वा न वा? न कृतमस्ति। तर्हि तस्य कथं कार्यभाक्त्वं भवति इति प्रश्नः। कार्यभाक्त्वं कथं भवति? तस्मात् शब्दात् ठक् इत्यादि प्रत्ययः भवितुं न अर्हति अथवा कदाचित् न भवितुम् अर्हति इति तत्र आशङ्काम् उपस्थापयति। कारणं
तस्य अनुच्चारणमस्ति, तस्य शब्दस्य अनुच्चारणमस्ति। अनुच्चारितेन तु कार्यबोधनम् अशक्यम् इति पूर्वपक्षः, अथवा एवम् पूर्वपक्षः नास्ति, एवम् आशङ्कां मनसि निधाय आचार्यः अग्रिमां कारिकाम् आरभते। ननु एवम् अग्नेर्ढक्, स्क्रीन् मध्ये दृश्यते, एतत् अग्नेर्ढक् इत्यादेः अर्थभूतस्यापि अग्नेय इत्यत्रत्य अग्निशब्दस्य उच्चारणे अर्थपरतन्त्रत्वात् कार्ये ठकादिभिर्योगः न स्यात्, अनुच्चारितेन तु कार्यबोधनम् अशक्यम् इत्यतः। अर्थात् पूर्वं भवन्तः किम् उक्तवन्तः, अग्नेर्ढक् इति शब्दः उच्चारितः, तस्य विशेषणत्वं प्रतिपादितं, सः इदानीं तु सः पश्यतु, यदा वयं शुक्लौः इति वदामः तत्र शुक्लशब्दस्यापि उच्चारणमस्ति, गौः इत्यस्यापि उच्चारणमस्ति। अत्र तु एक एव शब्दः अस्ति, अग्निशब्दः एकः एव अस्ति, सूत्रस्य शब्दः अपि अनन्तरम् अर्थः अपि। तत्र विशेषणं शुक्ल इति अस्ति, विशेष्यं गौः अस्ति। अत्र तथा नास्ति, अत्र तु शब्दः एव विशेषणं भवति, शब्द अग्निः एव विशेषणं भवति, अग्निशब्दः, तस्य तत्रापि अग्निशब्दः एव विशेष्यमपि भवति, अर्थः अपि भवति, उभयत्रापि अग्निशब्दः। अग्निर्ढक् इत्युक्ते किं वदामः वयं, उच्चार्यमाणः शब्दः अपि, अर्थात् विशेषणमपि अग्निशब्दः, विशेषमपि अग्निशब्दः। तर्हि विशेषणं विशेषणात् न भवति इति उक्तं। तर्हि अनुच्चारिताद् विशेष्याद् अथवा अनुच्चारिताद् अर्थाद् कथं भवति इति प्रश्नः। प्रश्नः अवगतः? कारण विशेषण विशेषम् इति द्वयम् आवश्यकम्। अत्र विशेषणमस्ति, विशेषं तु अनुच्चारितमस्ति, तर्हि तस्मात् कथं ढकादि भवति इति प्रश्नः। विशेषणमिति भागं स्वीकृत्य तत्र चर्चा। यदा शुक्लागावः शुक्लागौः इति वयम् उक्तवन्तः, केवलं शुक्ला इति वदति चेत् कार्यं न भवति, शुक्लागौः इति वक्तव्यं। तत्र विशेषण विशेष्यमस्ति, अत्र विशेषणमस्ति, विशेष्यं तदेव अस्ति, तर्हि कथं कार्यभक्तं भवति इति तस्मिन् विषये वदति। सामान्यमाश्रितं यद्यत् उपमानोपमेयोः तस्य तस्योपमानेषु धर्मोऽन्यो व्यतिरिच्यते इति। उपमान उपमेयोः, उपमान उपमेयोः इति यत्र उपमान उपमेय विषयः भवति तत्र उपमान उपमेयेषु तत्र एकम् उदाहरणं वदति। यदा उदाहरणं किमस्ति, ब्राह्मणवदधीते क्षत्रियः, ब्राह्मणाध्ययन तुल्यं क्षत्रियाध्ययनम् इति अस्ति। अथवा तत्र ब्राह्मणवदधीते क्षत्रियः, तत्र ब्राह्मणक्षत्रिययोः ब्राह्मणाध्ययनेन तुल्यं क्षत्रियाध्ययनम् इत्यत्र ब्राह्मणाध्ययन क्षत्रियाध्ययनयोः एकम् उपमानमस्ति, एकम् उपमेयमस्ति। उपमानमस्ति ब्राह्मणाध्ययनम्, उपमेयमस्ति क्षत्रियाध्ययनं। तदेव वदति किं कथं प्रतिपादयति, ब्राह्मणाध्ययनवत् ब्राह्मणवदधीते क्षत्रियः। तत्र उदाहरणे अध्ययनम्, अध्ययने या श्रेष्ठता अस्ति सा, एतत् सर्वं क्षत्रिये, अनन्तरं क्षत्रिय अध्ययन विषयकं प्रतिपादितमत्र। सत्यं खलु? ब्राह्मणवद अधीते क्षत्रियः,
तर्हि कस्य विषये प्रतिपादनम् अभवत्? क्षत्रियस्य प्रतिपादनम् अभवत्। क्षत्रियस्य अध्ययनविषये प्रतिपादनम् अभवत्, तस्य श्रेष्ठतापि अभवत् इति शब्दस्वरूपेण अवगमनम् अभवत्। परन्तु एतेन सह ब्राह्मणस्य अध्ययनं, तस्य अध्ययनस्य श्रेष्ठता तद् उक्तं नास्ति, तथापि तत्तु ज्ञायते। ब्राह्मणवद् अधीते क्षत्रियः इति उक्तं। कस्य अध्ययनविषये प्रतिपादयति? क्षत्रियस्य। कस्य अध्ययनस्य श्रेष्ठतां प्रतिपादयति? क्षत्रियस्य। तर्हि तद् वाचिकमस्ति। ब्राह्मणवद् अधीते क्षत्रियः इति वाचिकमस्ति। परन्तु तेन सह वयम् एतदपि अवगन्तुं शक्नुमः, ब्राह्मणस्य अध्ययनस्य श्रेष्ठतामपि वयं न उक्त्वा अपि अवगन्तुं शक्नुमः। वयम् अनुक्त्वापि। तत्र ब्राह्मणस्य अध्ययनं श्रेष्ठम् इति उक्तमस्ति वा? न उक्तं। तस्मिन् वाक्ये केवलम् एतदेव उक्तं, ब्राह्मणवत् क्षत्रियः अधीते। ब्राह्मणवद् अधीते क्षत्रियः। ब्राह्मणस्य अध्ययनं श्रेष्ठमस्ति इति तत्र वाचिकम् उक्तमस्ति वा? नास्ति। तथापि वयम् अवगच्छामः न, तत्र ब्राह्मणस्य अध्ययने श्रेष्ठता अस्ति इति वयं तु अवगतवन्तः। विना उक्त्वा अनुक्त्वा अपि वयम् अवगतवन्तः। तर्हि सर्वत्र सर्वकार्याणि उक्त्वैव अवगन्तव्यम् इति नास्ति। अनुक्त्वापि कार्याणि अवगच्छन्ति इत्यर्थः। तदेव उपमानोपमेयोः तत्र किमस्ति? यत् सामान्यम् अध्ययनम् अथवा गतम् अध्ययनगता श्रेष्ठता, यद् सामान्यमस्ति, अर्थात् उभयोरपि अस्ति। क्षत्रियेपि क्षत्रियस्यापि अध्ययनं चलति ब्राह्मणस्यैव, अनन्तरं क्षत्रियस्यापि अध्ययने श्रेष्ठता अस्ति ब्राह्मणस्य इति सामान्यधर्मः उभयत्रापि। एतस्य सामान्यधर्मः इत्युच्यते। यत्र उपमानोपमेयः भावः भवति, उपमाविषयः भवति, तत्र सामान्यधर्मः भवति। अत्र सामान्यधर्मः कः? उपमानोपमेयोः ब्राह्मणस्य